వక్షస్థల నిత్యవాస రసికాం తత్క్షాంతి సంవర్ధిని పద్మాలంకృత పాణి పల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాది గుణోజ్వలాం భగవతి వందే జగన్మాతరం. ఓం నారాయణ ప్రణయిన్యై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం, ఉత్తరాయణం, హేమంత ఋతువు, కృష్ణపక్షంతో కూడినటువంటి చివరి దినమైనటువంటి చక్కని అమావాస్య దినంగా పూర్వకంగా సాగుతూ ఉండేటువంటి చక్కని బుధవారం నాడు ఉత్తరాది ప్రాంతంలో మౌని అమావాస్య అనేటువంటి పేరుతో సాగుతున్నటువంటి పుణ్యవంతమైన దినం ఈ చక్కని బుధవారం నాడు. అదిగో అమ్మవారు శ్రేష్టమైనటువంటి మంత్రమూర్తిగా, మంత్రాక్షరి మంత్రస్థానాధీశ్వరిగా అద్భుతమైనటువంటి రీతితో ఆ తిరుచ్చుకనూరు మహాసామ్రాజ్ఞి అద్భుతమైనటువంటి క్లీంకార స్వరూపిణిగా, హ్రీంకారమూర్తిగా, శ్రీంపద అధిష్టాన మూర్తిగా ప్రకాశించేటువంటి దివ్య తంత్రస్వరూపిణి, మంత్రస్వరూపిణి అయినటువంటి మాత పద్మావతీ మాత చూడడానికి చక్కగా 12 సంవత్సరాల వయస్సులో నవోఢ అంటారు. అందమైనటువంటి అద్భుతమైనటువంటి కుమారిగా, యువతిగా భగవానుడైనటువంటి గోవిందుని యొక్క హస్తపద్మాన్ని అందుకునేటువంటి శుభంకరమైనటువంటి క్షణాలు. అదిగో భగవానుని హృదయం నుంచి ఆవిర్భవించినటువంటి దివ్యమూర్తి నారాయణ ప్రణయిని. ఆ నారాయణునికి చాలా ఇష్టమైనటువంటి ప్రణయాన్ని, ప్రేమను, అభిమానాన్ని అందించినటువంటి దివ్యమూర్తిగా ఆయన హస్తపద్మాన్ని అందుకోవడానికి సాగేటువంటి తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ ఉన్నటువంటి శుభంకరమైన అమ్మవారిని దర్శించి వారి అనుగ్రహం పొందుదాం. గోవింద. బ్రాహ్మణేష్వమృతగం హితంయేన దేవాః పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పాపమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామగం హిరణ్మయం తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పుణేమహే ఇంద్రస్వనేతే సహమా పునాతో సోమస్వస్త్యా వరుణః సమేజ్యా యమో రాజా ప్రవృణాభిః పునాతు మా జాతవేదామోర్జయంత్యా పునాతు భూర్భువః సువః తచ్చయ్యోరావృణేమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వన్యగాతు భేషజం షన్నో అస్తు ద్విపదే షంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. సత్యజ్యోతిష్మాగశ్చ శుక్రశ్చారతపాశ్చాద్యగ్నః ఏద్రంచ అన్యాద్రంచ సద్రంచ ప్రతే సద్రంచ
मितश्च सम्मेतश्च सभाराः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः एदृक्षास एतादृक्षास ओषणः सदृक्षास रथे सदृक्षास एताना मितासश्च सम्मितासो नो अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वतावाग्नश्च प्रघासे च सान्दपनश्च गृहमेधे च लीले च साके च अज्येषे इन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवेर्विशो मरुतो नो वर्त्मानो भवन् एवमिमं यजमानं देवेश्च विशो मानुषेश्च नो वर्त्मानो भूयासुः इमग्नस्तनमोर्जस्वन्दं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञसदनमावेशस्व घृतं मे मिक्षे घृतमस्य यो न घृते श्रुतो घृतं वस्य धाम अनश्वधमावाहमादयस्व स्वाहा कृतं वृषभवक्ष्य हव्यम् समुद्रादोर्मिर्मधो मां उदारदुपाज्ञ सुनासमामृतत्वमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मा शृण्वच्छस्यमानं चतुःशृङ्गो वमेद् गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वेषेर्ष सप्तहस्तासो अस्य वृथा बद्धो वृषभोरवेति महादेवमर्त्याम् आविवेश वृथा हितं पणिभिर्गुह्यमानङ्गवे देवासो घृतमण्डविन्दन् इन्द्र एकज्ञ एकं जजानवेनादेकज्ञ स्वधया निष्ठा दक्षुः एता अर्षन्ति हृद्यात् समुद्राच्छतव्रजा विपुनानावचक्षेः घृतस्य धारा अभिचाकशेमिरण्ययो वेदसो मध्या आसाम् सम्यक् श्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अभिचाकशेमिरण्ययो वेदसो मध्या आसाम् सम्यक् श्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्षन्त्योर्मयो घृतस्य मृगा एव क्षिपणो रेषमाणाः सिन्धोरिव प्रार्ध्वनेसो घटासो वातप्रमेयः पतयन्ति यक्पाः घृतस्य धारा अरुषाणवाजे काष्ठाभिन्दन्योर्बभिः पिन्वामाणः अभिप्रावन्दसमने वयोषाः कल्याण्यस्मयमानासो अग्निम् घृतस्य धारा समिधो न सन्तताजो शानाहर्यति जातवेदाः
कन्या इव वहतु मे तव ओ अञ्जन्जान अभिचाकषे मे यत्र सोमस्व कन्या इव वहतु मे तव ओ अञ्जन्जान अभिचाकषे मे वाजस्य नु प्रासवे मातरं महे मदेतिर्नाम वचसा करामहे यस्यामिदं विश्वं भुवनमा विवेश तस्यान्नो देवः साविता धर्मा साविषक् विश्वे अद्य मरुतो विश्वा ऊते विश्वे भवन्त्वग्नय समिद्धाः विश्वे नो देवा अवसागमन्तो विश्वामस्तु द्रवेणं वाजो अस्मे वाजो न सप्त प्रतिशश्चतस्रो वा परावताः वाजो नो विश्वेर्देवैर्धनसाता इहावतो वाजो नो अद्य प्रसोवादिदानं वाजो देवान् ऋतुभिः कल्पयाते वाजो हिमा सर्वा वेरञ्चकार सर्वा आशा वाज पतिर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयाते वाजो हिमा सर्वा वेरञ्चकार विश्वा आशा वाजपतिर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषादिभिः सोऽहं भाजग्नसनेयमग्ने पयः पृथिव्यां पय ओषधेषु पयोदि यन्तरिक्षे पयोधोः मयस्वते प्रदिशः सन्तो मह्यम् वाजश्च मे प्रसवश्च मे प्रयादिश्च मे प्रसेदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शोच मे चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च महात्मा च मे तनुश्च मे शर्मा च मे वर्मा च मे अङ्गानि च मे स्थेनि च मे परोज्ञेषु च मे शरीराणि च मायुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्ध्यश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे स्वपथ्यं च मे शुद्धं च मरुद्धश्च मे गुप्तं च मे क्लुप्तश्च मे मतिश्च मे यज्ञेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शेरं च मे लयश्च मे सोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम्
शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणञ्च मे भद्रञ्च मे श्लेयश्च मे पसेयश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यान् च मे द्रोणकलशश्च मे ग्रावाहनश्च मे दिशवान् च मे पोतभृश्च माधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् चित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे शयनञ्च मे सोषाश्च मे सुदिनञ्च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे प्रभुच मे पूर्णञ्च मे पूर्णतारञ्च मे कुयावञ्च मे क्षेदञ्च मे ण्णञ्च मे क्षुश्च मे यज्ञेन कल्पन्ताम् श्रीहयश्च मे यवाश्च मे भाषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गावश्च मे नावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अश्माश्च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखाताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीशञ्च मे त्रपोच मे श्यामञ्च मे लोकञ्च मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवा आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे पष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वेः च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे उपाग्नेश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुततीयश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यानि च मे द्रोणकलशश्च मे ग्रावाश्च मे दिशवने च मे पोतभृश्च माधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे अङ्गुलयश्वक्पारयोदिशश्च मे यज्ञेन कल्पन्ताम् परतञ्च मरुतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वक्षे वे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम्
एकाः च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकाः दश च मे एकाः दश च मे त्रयोः दश च मे त्रयोः दश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एक विज्ञासदिश्च मे एक विज्ञासदिश्च मे त्रयोः विज्ञासदिश्च मे यज्ञेन कल्पन्ताम् ఓం నమో భగవతే వాసుదేవాయ నమో నమః. నారాయణి ప్రణయినిగా సుప్రసిద్ధమైనటువంటి మాతృదేవత గీర్దేవతగా చక్కగా వేద విశేషాలతో కూడినటువంటి ఆ శుభాలను చక్కగా అందిస్తూ సమస్త ప్రాణులకు శుభాన్ని కలిగించేటువంటి కళ్యాణంలో భాగంగా అమ్మవారు అదిగో కీర్తించబడుతూ స్వీకరిస్తున్నారు కళ్యాణం. గీర్దేవతేతి గరుడధ్వజ సుందరీతి శాకంభరీతి శశిశేఖరవల్లభేతి సృష్టిస్థితి ప్రళయకేళిషు సంస్థితాయై తస్యై నమస్త్రిభువనైకగురోస్తరుణ్యై. మూడు లోకాలకు గురువుగా ఉన్నటువంటి స్వామి నారాయణుని యొక్క తరుణిగా నాయికగా ప్రకాశించేటువంటి మాతృమూర్తి మంత్రమూర్తి వేదమాతగా చెప్పబడుతూ గీర్దేవత అని చక్కగా కీర్తించబడుతోంది. గరుడధ్వజ సుందరి అని గరుడధ్వజాన్ని గరుత్మంతుణ్ణి తన పతాకంగా ధ్వజంగా జెండాగా కలిగిన స్వామికి ఇష్టమైనటువంటి నాయికగా గరుడధ్వజ సుందరి అని చెప్పబడుతోంది. అటువంటి ఆ తల్లి అదిగో సృష్టి స్థితి ప్రళయం అనేటువంటి మూడు కార్యాలను కూడా త్రిగుణాలతో చక్కగా నిర్వహిస్తూ రజోగుణంతో సృష్టిని, అలాగే సత్వగుణంతో స్థితిని, తమోగుణంతో లయాన్ని, సృష్టి స్థితి లయం అనేటువంటి మూడు కార్యాలలో త్రిగుణాలతో కూడినటువంటి దానివి అయి త్రిగుణాత్మిక అని చెప్పబడుతూ ఎవరైతే ప్రకాశమానంగా ఉన్నారో అటువంటి ఆ పరమాత్మ యొక్క శక్తి స్వరూపం మాయాశక్తి రూపం అద్భుతమైనటువంటి పద్మావతి దివ్య మంత్రమూర్తిగా అదిగో చక్కగా ప్రకాశిస్తూ స్వామివారి హృదయంతో పుష్పహార బంధాన్ని చక్కగా ఏర్పరచుకొని స్వీకరించి తన హృదయంతో స్వామి హృదయానికి బంధాన్ని ఏర్పరుచుకొని ఆయన సంకల్పానుసారం విశ్వరూపంలో అదిగో ప్రత్యక్షమై మాతృమూర్తి తమ యొక్క స్థానం మంత్రస్థానమైనటువంటి తిరుచుకనూరు దివ్య కళ్యాణ క్షేత్రంలో నిత్య కళ్యాణాన్ని స్వీకరిస్తూ భక్తులను అనుగ్రహిస్తున్నటువంటి శుభక్షణాలు. అదిగో అద్భుతమైనటువంటి వరప్రవరలు వధూప్రవరలతో చక్కగా వారిని ఆరాధించి ఆ తర్వాత ఉపాసనాగ్ని రూపంలో అమ్మవారి యొక్క కళ్యాణ విశేషంలో భాగంగా కైంకర్యపరులు యజ్ఞకార్య విశేషాన్ని ఆఘార కర్మను నిర్వహించడానికి సన్నద్ధమై వేదమంత్రయుతంగా ఆ కార్యాన్ని చేస్తున్నారు. దర్శించి అమ్మవారి అనుగ్రహం పొందుదాం. పద్మావతీ రమణ గోవింద గోవింద. మిత్రాయ యంతాసియమానః ఊర్జే త్వా పృష్టే త్వా ప్రజానాం త్వాధిపత్యాయ ఆయుర్యజ్ఞేన కల్పతాం ప్రాణో యజ్ఞేన కల్పతాం చక్షుర్యజ్ఞేన కల్పతాం శ్రోత్రైః యజ్ఞేన కల్పతాం వాగ్యజ్ఞేన కల్పతాం మనోః యజ్ఞేన కల్పతాం ఆత్మా యజ్ఞేన కల్పతాం పృష్ఠం యజ్ఞేన కల్పతాం బ్రహ్మ యజ్ఞేన కల్పతాం యజ్ఞో యజ్ఞేన కల్పతాం జ్యోతిర్యజ్ఞేన కల్పతాం స్వర్యజ్ఞేన కల్పతాం స్తోమశ్చ యజశ్చ రక్తసామ చ బృహశ్చ రథంతరం చ స్వర్దేవా అగన్మామృతా అభూమ ప్రజాపతే ప్రజా భూమ వేట్ స్వాహ.
यत् आकूतादित्या कूतात् समसुस्रोदिति सम् असुस्रोत् हृदः वा मनसः वा संभृतमिति संभृतं चक्षुषः वा तम् अनुप्रेति इहि सुकृतस्येति सुकृतस्य लोकं यत्र ऋषयः प्रथमजा इति प्रथमजाः ये पुराणाः एतं सधस्थेति सधास्थपरीति ते ददामि यम् आवहादित्या आवहात् शेवधिमिति शेवाधिं जातवेद इति जातवेदाः अन्वागन्तेत्यनु आगन्ता यज्ञपतिरिति यज्ञापतिः वः अत्र तं स्म जानीत परमे व्योमन्निति व्योमन् जानीतात् एनं परमे व्योमन्निति व्योमन् देवाः सधस्थ इति सधास्थाः विदारूपम् अस्य यत् आगच्छादित्या आगच्छात् पथिभिरिति पथिभिः देवयानैरिति देवयानैः इष्टापूर्ते इति इष्टापूर्ते कृणुतात् आविः अस्मै सम्प्रेति च्यवध्वम् अन्विति सम्प्रेति यात अग्ने पथः देवयानानिति देवयानान् कृणुध्वम् अस्मिन् सधस्थ इति सधास्थे अधीति उत्तरस्मिन्नित्युत्तरस्मिन् विश्वे देवाः यजमानः च सीदता प्रस्तरेणेति प्रस्तरेण परिधिनेति परिधिना सृचा वेद्या च बर्हिषा ऋचा इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत् इष्टं यत् परादानमिति परादानं यत् दत्तं या च दक्षिणा तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् येन सहस्रं वहसि येन अग्ने सर्ववेदसमिति सर्ववेदसं तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने दक्षिणाः युक्ताः यज्ञं वहन्ति ऋत्विजः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे येन अग्ने सुकृत इति सुकृतः पथा मधो ओहो धारा आह व्यानशुरिति विआनशुः तेन इमं यज्ञं नः वः सुवः देवेषु गन्तवे यत्र धारा आह अनपेता इत्यनपायिताः मधो ओहो घृतस्य च याः तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः सुवः देवेषु नः दधत् याः ते अग्ने समिध इति समिधः यानि धामा या जिह्वा जातवेद इति जातवेदः यः अर्चिः ये ते अग्ने मेडयः ये इन्दवः तेभिः आत्मानं चिनुहि प्रजानन्निति प्रजानन् उत्सन्न यज्ञ इत्युत्सन्न यज्ञः वै एषः यत् अग्निः किं वा अह एतस्य क्रियते किं वा न यत् वै अध्वर्युः अग्नेः छिन्वन् अन्तरेतीत्यन्तः एति आत्मनः वै तत् अन्तः एति याः ते अग्ने समिध इति समिधः यानि धामा इति आह एषा वै अग्नेः स्वयं चितिरिति स्वयं चितिः अग्निः एव तत् अग्निं छिनोति न अध्वर्युः आत्मनः अन्तः एति चतस्रः आशा आह प्रेति चरन्तु अग्नयः इमं नः यज्ञं नयतु प्रजानन्निति प्रजानन् घृतं पिन्वन् अजरं सुवीरमिति सुवीरं ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीना सुवर्गायेति सुवहागाय वै एषः लोकाय उपेति धीयते यत् कूर्मः चतस्रः आशा आह प्रेति चरन्तु अग्नयः इति आह दिशः एव एतेन प्रेति जानाति इमं नः यज्ञं नयतो प्रजानन्निति प्रजानन् इति आह सुवर्गस्येति सुवहागस्य लोकस्य अभिनीत्या इत्यभिनीत्यै
ब्रह्म समिदिति सम् इत् भवति आहुतीनामित्याहुतीनाम् इति आह ब्रह्मणा वै देवाः सुवर्गमिति सुवहागम् लोकम् आयन् यत् ब्रह्मण्वत्येति ब्रह्मण्वत्या उपदधातीत्युपदधाति ब्रह्मणा एव तत् यजमानः सुवर्गमिति सुवहागम् लोकम् एति प्रजापतिरिति प्रजापतिः वै एतम् ज्यैष्ठ्यकाम इति ज्यैष्ठ्यकामः नीति अधत्ता ततः वै सः ज्यैष्ठ्यम् अगच्छत् यः एवं विद्वान् अग्निम् छिनुते ज्यैष्ठ्यम् एव गच्छति मयि गृह्णामि अग्रे अग्निम् राजः पोषाय प्रजापतिरिति प्रजापतिः वै एषः यत् अग्निः तस्य प्रजा इति प्राजाः पशवः छन्दागंसि रूपं सर्वान् वर्णान् इष्टकानां कुर्यात् रूपेण एव प्रजामिति प्राजां पशून् छन्दागंसि अवेति रुन्धे अथो इति प्रजाभ्य इति प्राजाभ्यः एव एनं पशुभ्य इति पशुभ्यः छन्दोभ्य इति छन्दःभ्यः अवरुध्येत्यवरुध्य छिनुते मयि गृह्णामि अग्रे अग्निं राजः पोषाय सुप्रजास्त्वायेति सुप्रजाः त्वाय सुवीर्यायेति सुवीर्याय मयि प्रजामिति प्राजां मयि वर्चः दधामि अरिष्टाः स्याम तनुवा सुवीरा इति सुवीराः यः नः अग्निः पितरः हृत्स्विति हृतु सु अन्तः अमर्त्यः मर्त्यान् आविवेशेत्य आविवेशातम् आत्मन् परीति गृह्णीमहे वयं मा सह अस्मान् अवहायेत्यवहाय परेति गात् यत् अध्वर्युः आत्मन् अग्निम् अगृहीत्वा अग्निं छिनुयात् यः अस्य स्वः अग्निः तम् अपीति यजमानाय छिनुयात् अग्निं खलु वै पशवः अनु उपेति तिष्ठन्ते अपक्रामुका इत्यपक्रामुकाः अस्मात् पशवः स्युः मयि गृह्णामि अग्रे अग्निम् इति आह आत्मन् एव स्वम् अग्निं दाधार न अस्मात् पशवः अपेति क्रामन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृत् च आपः च अग्नेः अनाद्यम् अथ कस्मात् मृदा च अद्भिरित्यत्भिः च अग्निः क्षीयते इति यत् अद्भिरित्यत्भिः संयौतीति संयौति आपः वै सर्वाः देवताः देवताभिः एव एनं समिति सृजति यत् मृदा छिनोति इयं वै अग्निः वैश्वानरः अग्निना एव तत् अग्निं छिनोति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृदा च अद्भिरित्यत्भिः च अग्निः क्षीयते अथ कस्मात् अग्निः उच्यते इति यत् छन्दोभिरिति छन्दःभिः छिनोति अग्नयः वै छन्दागुंसि तस्मात् अग्निः उच्यते अथो इति इयं वै अग्निः वैश्वानरः यत् मृदा छिनोति तस्मात् अग्निः उच्यते हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति ज्योतिः वै हिरण्यम् ज्योतिः एव अस्मिन् दधाति अथो इति तेजः वै हिरण्यम् तेजः एव आत्मन् धत्ते यः वै अग्निम् सर्वतोमुखमिति सर्वतः मुखं छिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति गायत्रीं पुरस्तात् उपेति दधाति त्रिष्टुभं दक्षिणतः जगतीं पश्चात् अनुष्टुभमित्यनुस्तुभम् उत्तरत इत्युत्तरतः पङ्क्तिं मध्ये एषः वै अग्निः
सर्वतोमुख इति सर्वतः मुखः तं यः एवं विद्वान् चिनुते सर्वासु प्रजास्विति प्राजासु अन्नम् अत्ति सर्वाः दिशः अभीति जयति अथो इति दिशि एवादिशं प्रेति वयति तस्मात् दिशि दिक् प्रोतेति प्रा उत प्रजापतिरिति प्रजापतिः अग्निम् असृजता सः अस्मात् सृष्टः प्राङ् प्रेति अद्रवत् तस्मै अश्वं प्रतीति आस्यत् सः दक्षिणा एति अवर्तत तस्मै वृष्णिं प्रतीति आस्यत् सः प्रत्यङ् एति अवर्तत तस्मै ऋषभं प्रतीति आस्यत् सः उदङ् एति अवर्तत तस्मै बस्तं प्रतीति आस्यत् सः ऊर्ध्वः अद्रवत् तस्मै पुरुषं प्रतीति आस्यत् यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति सर्वतः एव एनम् अवरुध्येत्यवरुध्या चिनुते एताः वै प्राणभृत इति प्राणभृतः चक्षुष्मतीः इष्टकाः यत् पशुशीर्षाणीति पशुशीर्षाणि यत् पशुशीर्षाणीति पशुशीर्षाणि उपदधातीत्युपदधाति ताभिः एव यजमानः अमुष्मिन् लोके प्रेति अनिति अथो इति ताभिः एव अस्मै इमे लोकाः प्रेति भान्ति मृदा अभिलिप्येत्यभिलिप्य उपेति दधाति मेध्यत्वायेति मेध्यात्वाय पशुः वै एषः यत् अग्निः अन्नं पशवः एषः खलु वै अग्निः यत् पशुशीर्षाणीति पशुशीर्षाणि यं कामयेत कनीयः अस्य अन्नं स्यात् इति सन्तरामिति संतराम् तस्य पशुशीर्षाणीति पशुशीर्षाणि उपेति दध्यात् कनीयः एव अस्य अन्नं भवति यं कामयेत समावत् अस्य अन्नं स्यात् इति मध्यतः तस्य उपेति दध्यात् समावत् एव अस्य अन्नं भवति यं कामयेत भूयः अस्य अन्नं स्यात् इति अन्तेषु तस्य व्युदूह्येति वि उदूह्य उपेति दध्यात् अन्ततः एव अस्मै अन्नम् अवेति रुन्धे भूयः अस्य अन्नं भवति स्तेगान् दग्गिष्ट्राभ्यां मण्डूकान् जम्भेभिः आदकां खादेन ऊर्जं सगं सूदेनेति संसूदेन अरण्यं जाम्बीलेन मृदं बर्स्वेभिः शर्कराभिः अवकाभिः शर्कराम् उत्सादेनेत्युत्सादेन जिह्वाम् अवक्रन्देनेत्यवक्रन्देन तालुं सरस्वतीं जिह्वाग्रेणेति जिह्वा अग्रेण संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोमसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वनातभग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
జౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖరాజ్య భారంబు నిలుప పతి మదన సుఖరాజ్య భారంబు నిలుప
वाजं हनूभ्यामिति हनूभ्याम् अपह आस्येन आदित्यान् श्मश्रुभिरिति श्मश्रुभिः उपयाममित्युपयामम् अधरेण ओष्ठेन सत् उत्तरेणेत्युत्तरेण अन्तरेण अनूकाशमित्यनूकाशम् प्रकाशेनेति प्रकाशेन बाह्यं स्तनयुत्नुं निर्बाधेनेति निबाधेन सूर्याग्नि इति सूर्य अग्नि चक्षुर्भ्यामिति चक्षुः भ्यां विद्युताविति विद्युतौ कनानकाभ्याम् अशनिं मस्तिष्केन बलं मज्जभिरिति मज्जाभिः कूर्मान् शफैः अच्छलाभिः कपिञ्जलान् सामकुष्ठिकाभिः जवं जङ्घाभिः अगदं जानुभ्यामिति जानुभ्यां वीर्यं कुहाभ्यां भयं प्रचालाभ्यामिति प्राचालाभ्यां गुहां उपपक्षाभ्यामित्युपपक्षाभ्याम् अश्विनौ अगुंसाभ्याम् अदितिं शीर्ष्णा निरृतिमिति निहिरितिं निर्जाल्मकेनेति निजाल्मकेन शीर्ष्णा योक्त्रं गृध्राभिः युगम् आनतेनेत्यानतेन चित्तं मन्याभिः संक्रोशानिति संक्रोशान् प्राणैरिति प्राणैः प्रकाशेनेति प्रकाशेन त्वचं पराकाशेनेति पराकाशेन अन्तरां मशकान् केशैः इन्द्रं स्वपसेति सु अपसावहेन बृहस्पतिं शकुनि सादेनेति शकुनि सादेन रथम् उष्णिहाभिः मित्रावरुणाविति मित्रावरुणौ श्रोणीभ्यामिति श्रोणीभ्याम् इन्द्राग्नि इति इन्द्रा अग्नि शिखण्डाभ्याम् इन्द्रा बृहस्पति इति इन्द्रा बृहस्पति ऊरुभ्यामित्यूरुभ्याम् इन्द्रा विष्णु इति इन्द्रा विष्णु अष्ठीवद्भ्यामित्यष्ठीवद्भ्याम् सवितारं पुच्छेन गन्धर्वान् शेपेन अप्सरसः मुष्काभ्याम् पवमानं वायुना पवित्रं मित्याक्रमणं स्थूराभ्याम् प्रतिक्रमणमिति प्रतिक्रमणं कुष्ठा ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
జయలక్ష్మీ వరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవమ్మా ఏలేవు లోకములు మమ్మేలవమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా